सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। आत्मसाक्षात्काराय अर्हता। कदाचित् कश्चन साधकः महात्मानं कञ्चित् उपसर्प्य प्रार्थितवान्, महात्मन्, अहम् आत्मसाक्षात्कारं प्राप्तुम् इच्छामि, कृपया तदर्थं मार्गः दर्श्यताम् इति। महात्मा एकं मन्त्रम् उपदिश्य, एतं वर्षं यावत् जप, वर्षानन्तरम् एतस्यामेव तिथौ स्नात्वा मत्समीपम् आगच्छ इति अवदत्। एतत् अङ्गीकृत्य साधकः ततः निरगच्छत्। वर्षम् अतीतम्। महात्मा काञ्चित् मार्गसम्मार्जिकाम् आहूय अवदत्, अद्य मां द्रष्टुं कश्चन आगमिष्यति, भवती सम्मार्जन्या धूलिम् उत्पाद्य धूल्या तं स्नापय इति। मार्गसम्मार्जिका तथैव अकरोत्। साधकः तां प्रहर्तुम् उद्यतः। सा ततः अधावत्। किञ्चित् दूरम् अनुसृत्य धावित्वा अपि ताम् अप्राप्य साधकः प्रत्यागत्य पुनः स्नात्वा महात्मसमीपं गतवान्। इदानीमपि त्वं सर्पः इव दंशनाय प्रयतसे, पुनरपि वर्षं यावत् मन्त्रजपं कृत्वा अग्रिमे वर्षे एतस्मिन् एव दिने आगच्छ इति असूचयत् महात्मा। अनन्तरवर्षे साधकस्य आगमनदिने महात्मा पुनः ताम् एव सम्मार्जिकाम् आहूय अवदत्, अद्य भवती सम्मार्जन्या तं स्पृश इति। सः मां प्रहरेत्। सम्मार्जिका अवदत्, न प्रहरिष्यति सः, कानिचन निन्दावचनानि वदेत् तावदेव, महात्मा अवदत्। सम्मार्जिका महात्मना यथा उक्तं तथैव अकरोत्। साधकः कानिचन निन्दावचनानि उक्त्वा पुनः स्नात्वा महात्मनः समीपम् अगच्छत्। महात्मा अवदत्, दशनं परित्यक्तं, किन्तु फूत्कारः न दूरीकृतः। एवं स्थिते आत्मसाक्षात्कारः कथं प्राप्येत? वर्षं यावत् पुनरपि जपं कृत्वा वर्षानन्तरम् अस्मिन्नेव दिने आगच्छ इति। वर्षम् अतीतम्। यदा साधकः आगच्छन् आसीत् तदा महात्मा कर्मकर्याः द्वारा अवकरैः स्नानम् अकारयत्। तथापि साधकः शान्ततया एव आसीत्। सः प्रसन्नमुखतया तां नमस्कृत्य, मातः, महान् उपकारः कृतः तत्र भवत्या, पुनः पुनः परीक्ष्य उत्तीर्णतां प्राप्तुं मम साहाय्यं कृतं, नितराम् उपकृतः अस्मि इति उक्त्वा तां नमस्कृत्य गत्वा पुनरपि स्नात्वा महात्मनः समीपम् अगच्छत्। महात्मा तम् आलिङ्ग्य पार्श्वे उपवेश्य, अद्य योग्यता निरूपिता त्वया इति उक्त्वा तं ब्रह्मस्वरूपादिकं बोधितवान्।